श्री शैलपुत्री स्तोत्रम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। प्रथमदुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। प्रथमदुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। प्रथमदुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। प्रथमदुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। प्रथमदुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। प्रथमदुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। प्रथमदुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। प्रथमदुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। प्रथमदुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। प्रथमदुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। प्रथमदुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्।